भवन्ति समतिम् अमृतलविदेशजां हाय कुम्भमनं बारे दया करमते प्रभु गजानन। तव प्रिय तव पिताङ्क महिमा सिया करिविराञ्चन दया कर दीन प्रभु गजानन। तव श्री चरण तले सदा लगाइन मन दिन बुद्धि मन्तरन्ते एकिता पुराण। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। नमस्ते परम ब्रह्म नमस्ते परम आत्मने निर्गुणाय नमस्तुभं साधुपाय नमो नमः। अखण्डमण्डलकारं व्यापदेनं चराचरं तत्त्वं दर्शनं जेनं तस्मै श्रीगुरुः नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर साक्षात् गुरु परम ब्रह्म तस्मै श्रीगुरुः नमः। अज्ञानं तिमिरन्धस्य ज्ञानञ्जनशलाकया चक्षुर्मीलितं तस्मै श्रीगुरुः नमः। वन्दे देव वन्दे देव उपमापति सुरगुरु वन्दे जगत कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनापतिं वन्दे सूर्यशशाङ्कं वह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाशय च वरदं वन्दे शिवशङ्करं। नमः शिवाय नमः शिवाय शान्ताय कारणं देव हेतवे निवेदयामि सामान्यं तमं परमेश्वरम्। दिव्यकुण्डलहारमण्डलमस्तकजलोलितं गाढपुण्डलोत्रचन्द्रशीतलभासितं हस्तनिर्मलदण्डे त्रिशूलभाले कौशोधारितं हे शिवापति पार्वतीपति त्राहि मां भवसागरं। ब्रह्मरूपिणि विष्णुमोहिनी सर्वक्षेत्री शोभितं देहधारिणि विष्णुवासिनि रूपकामिनि सूचितं देवकामिनी नागवन्दिनी सर्वसुरमुनि शोभितं हे शिवापति पार्वतीपति त्राहि मां भवसागरं। वह्निकर्पूररूपभास्कर पादिलेपुरगर्जितं चन्द्रभास्कर कान्तिप्रभाकर कर्मघेश्वर सूचितं भूतखेचर सिंहं सार्दूलप्रेतभूषणभूषितं हे शिवापति पार्वतीपति त्राहि मां भवसागरं। पद्मलोचन नन्दिवाहन शेषभूषणभूषितं भस्मलेपन कर्मधारण सृष्टिधारण पालितं पञ्चानन काममदन योगसाधन साधितं हे शिवापति पार्वतीपति त्राहि मां भवसागरं। देवकिन्नर देवगोचर भूधराधर भूषितं आदिगोचर जानकीवरमन्त्र साधन साधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हरवासितं हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। আমরা ସେଟା ତୁଳସୀ ପତ୍ର ଯାହା ଥିଲା, ସେ ତୁଳସୀ ପତ୍ର ସେଟା ସବୁ ଏତା କରି ପାଣି ଛଡ଼େଇ ଦିଅ। କଦଳୀ ପତ୍ର ଯୋଉ ଅଛି, ବେଲା ପତ୍ର ଅଛି, ସେଟା ଏତା କରିଦିଅ। ଆମେ ହାତ ଭଲ ଏମିତି। ଆଲତି আমি ফটো উঠে নি আমি। এটা।